पञ्चमोऽध्यायः ॐ भुः ॐ भुवः ॐ स्वः हरिः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुव्यावुतते नमः जाते वा तनोरघोरापापकाशिनी पापकाशिनी शन्तमया गिरिशन्ता विचाकीः जामेखुङ्गिरिशन्त हस्ते बिभर्षस्तवे शिवाङ्गिरिद्रताङ्कुरु माहि दोषेः कुरुखाञ्जगत शिवे न च सत्त्वा गिरिशच्छवदामसिगदयक्ष्मकोऽसुमना असदयवोचदभिवक्ता प्रथमो दैवोऽभिखक ैश्च सर्वाञम्भयाम् सर्वाश्च धातु धान्यो धराचीः परासुवा असौ यस्ताम्ब्रो अरुण उत बब्रोः सुमङ्गलः चे चैनो रुद्रा अभितो दुश्रिताः सहस्रशो वे धा गोहे असौ योऽव सर्वपि नीलग्रीवो विलोहितः उतैरङ्गोपादसरान्ददसरान्दोदाहार्यः अद्रस्रंद सदृष्टो निणयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथोजे अस्य सत्वादो हन्ते लोकरान् नमः प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्जम्माश्च ते हस्त इकवः पराता भगवो विजन्दनुः कवर्धिनो विशल्यो बाडवा उत देशाङ्गस्य जा इकवस्य लेखाङ्गदेः चापे हेतिर्मि दृष्टमहस्ते बभूव पे धनु तयास्मान् विश्वतस्तमायक्ष्माया परिभुज परिते ते धन्वनो हेतिरस्मान् प्राणक्तो विश्वतः अथोज एको दिस्तवारे अस्मान्निदेहिताम्ब अवतत्य धनुष्प्रग्गुम् सहस्राक्षसते खुदे निषे जल्याम् मुखा शिवो नः सुमना भव नमस्त आयुधाया नातय दृष्णवेददे नमो बाव्यन्तवदन्वदे मानो महन्तमुतमानो प्रभक्तम् मान उक्षन्तमुतमान उक्षितम् मा बालोपदे पितर बोतमातरम् मान न्वोद्ररीरिखः मानस्तोकेतनये मान आयुखि मानो गोखुमानो अश्वे खुरीरिखः मानो वीराद्रभामि नो वरीर नमो हिरन्यबाहवेशेनान्ये दिशम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सक्ञ्जराय पीक्षीमते पथीनं पतये नमो नमो हरिकेशायोपवीतिने पवीतिने पतये नमः नमो व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगताम् पतये नमो नमो रुद्राय तदायिने क्षेत्राणाम् पतये नमो नमः सूताया ह्यैवनानाम् पतये नमः नमो रोहिताय स्थपतये वृक्षाणम् पतये नमो नमो भुवन्तये वारिवस्त्रेतायौषधीनम् पतये नमो नमो मन्त्रिणे वाणिजायक्षाणाम् पतये नमो नम चैर्गोखाया क्रन्दयते पतीनाम् पतये नमः नमः कृष्णायतया धाव सद्वनाम् पतये नमो नमः सहमानायव्याव्यारिणीनाम् पतये नमो नमो धिखाङ्गिणे ककुभायस्ते नानाम् पतये नमो नमो पतये नमः नमो वञ्चते परिवञ्चते स्तायूनाम् पतये नमो नमो निखङ्गिण इहुदिमते तस्कराणाम् पतये नमो नमः सर्कायिभ्यो जीगा घोषद्भ्यो मुष्णताम् पतये नमो नमो धीमद्भ्यो न सञ्चरद्भ्यो विक्रेन्तानाम् पतये नमः नम उष्णे गिणे गिरिचराय गोलोञ्चानाम् पतये नमो नम एको मद्भ्यो धन्वायिव्यश्च वो नमो नम आतन्वानेभ्यः प्रदिदधानेर्य वो नमो नम आयत्सद्व्योऽ सद्व्यस्तवो नमः नमो विसृजद््यो विद्यद्वश्यवो नमो नमः स्वापदभ्यो दा व्रदपश्यावो नमो नमः शयानेभ्य आसीने वश्यावो नमो नमास्तिस्तद्भ्यो दा वदपश्यावो नमः सभाभ्यः स्वभावो नमो नमो श्वेभ्यो श्वापदे व्यश्चा वो नमो नमः ो नमः नमो गणेभ्यो गणपति वृशवो नमो नमो व्रातेभ्यो व्रातपति वृशवो नमो नमो गृत्सेभ्यो गृत्सपति वृशवो नमो नमो विरूपेभ्यो विश्वरूपे भो नमः नमः सेनाभ्यः सेनानिभ्यश्च नमो नमो राधिव्यो अरथेभ्यश्च नो नमो नमः क्षत्रिव्यः सङ्ग्रही वो नमो नमो माद्व्यो पर्वकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारे वश्यवो नमो नमः कुलालेभ्यः कर्मारेभश्यवो नमो नमो निखादेभ्यः पुञ्जिष्ठेभश्यवो नमो नमः स्वानिभ्यो मृगयोगश्च वो नमः नमः शव्यः शपदिभ्यश्च नमो नमो भवाय चरुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रुतिकण्ठाय च नमः कपर्रिरे च वित्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मी दुष्टमाय चे च नमो रस्वाय च वामनाय च नमो बृहते च वरि च नमो वृद्धाय च समृषे च ग्राय च प्रथमाय च नम आशवे च जिराय च नमः शीघ्राय च शिभ्याय च नम ऊर्म्याय च वस्वन्याय च नमो नाभेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नभो मध्यमाय च भगवाय च नमो जगन्या नमः सोऽभ्याय च प्रतिसर्याय च नमो यम्याय च क्षेम्याय च नमः शोक्याय चावसन्याय च चा नम उर्वर्याय च खल्याय च नमोऽन्याय च क्षाय च नमः श्रवाय च प्रतिश्रवाय च नव आशुकेणाय चाशुरताय च नमः शूराय च च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुव्याय च हनन्याय च नमो वृष्णवे च प्रमृशाय च नमो निखङ्गिणे चे बुधिमते च नमस्तीक्ष्णे खवे चायुधिने च चा नमः सायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः कात्याय च नीव्याय च नमः कूल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च च नमो वीर्याय चाय च नमो वेयाय च विद्युत्याय च नमो वर्ग्याय च वर्ग्याय च नमो वाद्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्ब्राय चारुणाय च नमः शम्भवे च पशुपतये च नम्राय च भीमाय च नमोऽग्रेवदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः चावार्जाय च च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्ध्याय च पुल्याय च नमः त्याय च च नमः सिकत्याय च प्रभाज्याय च नमः किकौशिलाय च क्षणनाय च नमः कपदिने च पुलस्तये च नम ईरिण्याय च प्रपथ्याय च <Lehr> नमो वृध्याय च गोष्ट्याय च नमस्तालव्याय च गेह्याय च नमो रगत्याय च निवेद्याय च नमः आत्म्याय च हरेष्टाय च नमः शुक्याय च हरित्याय च नमः पागुसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्याय च नमः पर्णाय च पर्णशदाय च नमःुरमाणाय चा विनते च नमः आखिदते च प्रखिदते च नम हि गुकृव्यो दासव्यश्च वो नमो नमो भीकेभ्यो देवानाद्गुणृदयेभ्यो नमो ऋजन्मयेभ्यो नमो विक्षिरत्केभ्यो नमः आदिरहतेभ्यः प्रापे अन्धसस्पते दरिद्रनीललोहित आसाम् प्रजानामेकाम् पशूनाम् मा भेर्माणोऽ मोचनः केञ्च नाम मत इमार्द्राय तवसे कपर्धिने क्षयद्वीराय प्रभरामहे मतिः शमासनि पदे विश्वम् विश्वाम् पृष्टाम् ग्रामे अस्मिन्नातु रम् जापे रुद्र शिवा तनूः शिवा विश्वाहा भेखजी शिवा तस्य भेखजी दयानो मृण जीवसे परिणो रुद्रस्य हेतिर्वेणक्तु परिपेखस्य दुर्मतिरगायोः नमस्ते राम भगवत्स्य अनुपामेय दवस्तोकाय यत्नययम रेडा मेढुष्टम शिवताम शिवो नह सुमना भवा परमे रक्षायुधान् नेदायकतेम बसाना आचार पिनाकं विप्रदा गहे विकिरित विलोहित नमस्ते अस्तु भगवः शास्ते सहस्रको हे तयोऽन्यस्मान्निव पन्तु ताः सहस्राणि सहस्रशो बाह्वोस्तव हेतयः सा भगवः पराचीना मुखाग्रदे असङ्ख्याता सहस्राणि ये रुद्रा अभिभूम्याम्मा एकागुसहस्रयो जने वदन्वानि तन्मसि अस्मिन् महत्यर्णवेन्तर्क्षे भावा अधिकागोसहस्रयोसे नीलग्रीवाः शितिकण्ठा देवघ्रुम् रुद्रा उपश्रिताः सहस्रयोसे नीलग्रीवाः शितिकण्ठाः शर्वाः अधः क्षमाचराः रेखाकुसहस्रयोजने वदन् वानि तन्मसि जेवेक्षे कुशपिञ्जराणीलग्रीवा विलोहिताः रेखाकुसहस्रयोजने वदन् वानि तन्मसि जे भूतानामभिपतयो विशिखा सह गपदिनः रेखाकुसहस्रयोजने वदन् वानि तन्मसि जे पथाम् पथि रक्षय ऐल्रेदा आयुर्युतः एकाकोसहस्रयो जने मदन्वानि जे जेतीर्थानि प्रचरन्ति शृकाहस्तानि खङ्गिणः एकाकोसहस्रयो जने मदन्वानि तन्मसि जेन्ने खु पात्रे खु पिबतो जनान्ना एकाकुसहस्रयोजने वदन्वानि तन्मसि जतावन्तश्च दिशो रुद्रावितस्थिरे एकाक्रसहस्रयो जने वदन् वानि तन्मसि रुद्रेभ्यो ये दिवि दिवियेखम् वरेखमिखवः ो दश प्राचिर्दश दक्षिणा दश प्रतीचिर्दशोरीचिरशोर्द्वाः हेभ्यो नमोऽस्तु ते नो वन्तु ते नो मृणयान्तु ते सन्दिग्मो जनो धर्मा नमोऽस्तु रुद्रेव्यो जयन्तैर्षे जेखाम्बाप इखवः ो दश प्राचिर्दश दक्षिणा दश प्रतीचिर्दशोरीचीर्दशोर्ध्वाः येभ्यो नमोऽस्तु ते नो वन्तु ते नो मृणयन्तु ते सन्दिग्मो जनो देष्टितमेखम् जम्भे नमोऽस्तु रुभ्रेभ्यो जे पृथिव्याम् जेखम् मन्नमिखवः ्यो दश प्राचेर्दश दक्षिणादश प्रतीचेर्दशोरीचेर्दशोर्द्वाः येभ्यो नमोऽस्तु ते नो मन्तु तेऽनो मृणयन्तु ते सन्दिग्मोजस्तनो देक्षितमेखाञ्जम्भेर्मः ओम्भुः भुवः ओम् स्वः ओम्